महाभारतम् मध्यरात्रसमये जरासन्धः अतिथीनाम् वचनम् स्मरन् यज्ञशालाम् आगत्य कृष्णमुद्दिश्य स्वामिन् भवन्तः सर्वे स्नातकाः इव दृश्यन्ते स्नातकाः पुष्पमालाम् न धरन्ति गन्धलेपनम् न कुर्वन्ति किन्तु भवतः पुष्पमालाम् धृतवन्तः सन्ति गन्धेन लेपनम् कृतवन्तः सन्ति अपि ುಜಯೋನು ಬ್ರಾಹ್ಮಣವೇಷಧಾರಿಣ ಕ್ಷತ್ರಿಯ ಇವ ದೃಶ್ಯ ಸತ್ಯಂತ ಕೇ ಕೂತ ಉ ब्राह्मणाः क्षत्रियाः वैश्याः च स्नातकाः भवितुम् अर्हन्ति वयम् क्षत्रियस्नातकाः महिमबलात् वयम् ब्राह्मणाः इव दृश्यामहे मित्रस्य गृहम् साक्षान्मार्गेण शत्रोः गृहम् परोक्षमार्गेण च प्रवेष्टव्यम् इति ज्येष्ठाः वदन्ति भवान् अस्माकम् शत्रुः अतः परोक्षमार्गेण वयम् भवतः क्षेत्रम् प्रविष्टवन्तः भवता सह वैरत्वम् अस्ति इति कारणतः भवता क्रियमाणा पूजा अस्माभिः निराकृता अस्माकं बाहुबलं शौर्यपराक्रमादयः च भवते प्रदर्शनीयाः इति उद्देशेन वयम् अत्र आगतवन्तः स्मः इति तदा जरासन्धः कृष्णमुद्दिश्य बहुधा चिन्तितम् चेत् अपि भवतां द्वेषस्य कारणम् अहम् न ज्ञातवान् अहम् कथं भवतां शत्रुः भवेयम् निरपराधिनम् माम् शत्रुम् मन्यते खलु भवन्तः कथम् एतत् किम् एतत् धर्मविरुद्धम् न इति पृष्टवान् तदा कृष्णः कञ्चित् महापुरुषः स्वस्य कुलधर्मस्य आचरणार्थम् भवता सह योद्धम् अस्मान् अत्र प्रेषितवान् अस्ति अनेकान् राज्ञः बन्धने स्थापयित्वा एकैकश प्रतिदिनम् भैरवाय बलिरूपेण अर्पयन् भवान् कथम् निरपराधी भवितुम् अर्हति यह कीदश धर्म भवान पीड़म सी त रक्षिगता दुष्टकारियावीयाजुन विनाश प्राप्तवा बंधने स्थिता मोचयि मनुष्य इव व्यवहर नोचे अस्मिह क्राह्मणा अभी तो क्षत्रियाुद्धा आगता ज्ञात इतःपरम् किम् नामगोपनेन नामधामादिकम् वदन्तु तावत् इति उक्तवान् जरासन्धः तदा श्रीकृष्णः हसन् यदि अस्माकं परिचयस्य प्राप्तौ एव भवतः विशेषकुतूहलं तर्हि शृणोतु तावत् अहम् अस्मि श्रीकृष्णः एतौ च भीमार्जुनौ इति उक्तवान् कृष्णस्य वचनं श्रुत्वा कुपितः जरासन्धः मया पराक्रमेण बद्धा राजानः भवद्विषयकभयेन विमोक्तव्या भवद वा मया सह युद्धम् करणीयम् एव इति यदि भवताम् इच्छा तर्हि सैन्यम् आनयन्तु अथवा भवद्भिः सहैव युद्धम् भवतु भवत्सु एकेन सह वा सर्वैः सह वा योद्धम् अहम् सिद्धः इति उक्तवान् अनन्तरम् जरासन्दः पुत्रस्य सहदेवस्य पट्टाभिषेकम् कृत्वा युद्धार्थम् सन्नद्धः सन् आगतवान् युद्धार्थम् अस्मासूयम् कमपि चिनोतु इति उक्तवान् कृष्णः जरासन्धः भीमम् चितवान् स्वस्य किरीटम् निष्कास्य केशान् बद्ध्वा भीमेन सह युद्धार्थम् सन्नाहम् आरब्धवान् सः तदनन्तरम् भौ अपि मदगजौ इव मल्लयुद्धम् आरब्धवन्तौ नगरस्थाः विविधवर्गीयाः जनाः मल्लयुद्धदर्शनार्थम् आगतवन्तः मल्लयुद्धं कार्तिकशुक्लप्रतिपदः त्रयोदशीपर्यन्तं प्राचलत् चतुर्दश्यां कृष्णः भीमम् उद्दिश्य भीम इदानीम् जरासन्धः शक्तिहीनः जातः अस्ति अद्य एव केनञ्चित् उपायेन तं मारयतु इति उक्तवान् कृष्णस्य वचनेन नवोत्साहं प्राप्तवान् भीमः जरासन्धं सहजतया वशीकृत्य सिंहः इव गर्जन् मारितवान्

अयम् भोः राजानः धर्मराजः राजसूययागं कुर्वन् अस्ति भवद्भिः तस्य साहाय्यम् करणीयम् इति उक्तवान् सर्वे सन्तोषेण एतम् जरासन्धस्य पुत्रः सहदेवः उपायनादिकम् स्वीकृत्य पुरोहितेन सह कृष्णस्य समीपम् आगतवान् कृष्णः तेन आनीतम् उपायनं स्वीकृत्य तं मगधदेशस्य राजा इति उद्घोषितवान् अनन्तरम् कृष्णः जरासन्धस्य रथे भीमार्जुनौ उपवेश्य इतरैः राजभिः सह इन्द्रप्रस्थम् आगतवान् धर्मराजेन मिलित्वा दैवानुग्रहेण भवतः अनुजौ सकुशलम् प्रत्यागतवन्तौ मल्लयुद्धे भीमेन जरासन्धः मारितः एते सर्वे जरासन्धेन कारागृहे स्थापिताः राजानः इति विवृतवान् धर्मराजः समानादरेण सर्वान् स्वीकृत्य प्रेषितवान् अनन्तरम् कृष्णः जरासन्धस्य रथम् आरुह्य द्वारकाम् प्रतिगतवान् दिनान् अनन्तरम् अर्जुनः धर्मराजम् उद्दिश्य मम समीपे गाण्डीवधनुः अग्निदेवेन दत्तः रथः विशिष्टानि अस्त्राणि च सन्ति अतः दिग्विजयार्थं गत्वा राजस्य धनकोषम् पूरयिष्यामि भीमादयः अपि दिग्विजये अतीव उत्सुकाः सन्ति यदि वयम् सर्वे दिग्विजययात्राम् कुर्याम तर्हि कोशः विना क्लेशम् पूर्णः भवेत् इति उक्तवान् अर्जुनस्य वचनेन सन्तुष्टः धर्मराजः उत्तमे मुहूर्ते उत्तरदिशि अर्जुनं दक्षिणदिशि भीमं पूर्वदिशि सहदेवं पश्चिमदिशि नकुलं च प्रेषितवान् स्वयम् धर्मराजः राजधान्याम् स्थित्वा राज्यदिशि गतः अर्जुनः जितवान् ततः अनर्थः कालकूटः सुमण्डलः इत्यादीनाम् देशानां राज्ञः अपि सः जितवान् ततः सः महापराक्रमी शाकलद्वीपस्य राजा प्रतिविन्ध्यः अपि पराजयम् प्राप्तवान् प्राग्ज्योतिषपुरुषस्य राज्ञः भगदत्तस्य परिवारे किरातकाः नीचाः च आसन् भगवद्दत्तः अर्जुनेन सह अष्टदिनानि यावत् युद्धम् कृत्वा जयम् प्राप्तुम् अशक्नुवन् अन्ते स्नेहपूर्वकम् सन्धिम् कृतवान् अर्जुनः भगवद्दत्तम् उद्दिश्य मम अग्रजः धर्मराजः राजसूययागम् कृत्वा साम्राज्यस्य विस्तारम् कर्तुम् इच्छति तदर्थम् बहु धनम् आवश्यकम् अतः भवान् साहाय्यरूपकेण प्रभूतम् धनम् ददातु अहम् अन्यत् किमपि न इच्छामि इति उक्तवान् भगवद्दत्तः अर्जुनाय धनम् दत्त्वा नमस्कृतवान् अर्जुनः एवम् राज्ञः जित्वा उपायनानि स्वीकुर्वन् किं किम्पुरुषान् गन्धर्वान् च पराजित्य कुरुप्रदेशस्य हरिवर्षनामकं किञ्चित् नगरं प्राप्तवान् तत् नगरमपि जेतुम् प्रयत्नम् कृतवान् सः तस्य एतम् प्रयत्नं, प्रयत्नं दृष्ट्वा तत्रत्याः द्वारपालकाः एतत् नगरम् जेतुम् भवान् न शक्नोति स्वस्य मानरक्षणम् कर्तुम् इच्छति चेत् भवान् प्रतिगच्छतु इति उक्तवन्तः दीर्घदेहिनः महावीराः ते द्वारपालकाः स्वस्य नगरस्य वैशिष्टस्य विवरणम् अपि कृतवन्तः एतत् नगरम् यः प्रविशति सः किमपि द्रष्टुम् न शक्नोति मानवशरीरेण जेतुम् अशक्यम् अस्ति एतत् नगरम् भवान् यत् इच्छति तत् याचताम् दद्मः इति उक्तवन्तः च धर्मराजेन क्रियमाणम् यागम् ज्यविस्तारणाभिलाषाम् च विवृत्य अर्जुनः धनस्य आवश्यकताम् निवेदितवान् ते राशिरूपेण धनम् वज्रवैढूर्याणि विशेषजातीयानाम् चर्माणि च समर्पितवन्तः एवम् अर्जुनः स्वेन आनीतम् धनराशिम् विविधानि वस्तूनि च धनकोशे योजितवान् ससैन्यम् प्रस्थितः भीमः अपि

चेदिदेशस्य राजा शिशुपालः सन्तुष्टः अभवत् सः कानिचन दिनानि यावत् भीमस्य सत्कारं कृत्वा गमनसमये राजसूययागार्थं प्रभूतं धनं दत्त्वा प्रेषितवान् भीमः ततः प्रस्थाय अनेकान् राज्ञः जयन् मगधदेशम् आगतवान् तद्देशस्य राजतः सः देवात् विविधानि उपायनानि प्राप्तवान् सः ततः मगधराज्यस्य साहाय्येन पौण्ड्रकवासुदेवम् समुद्रतीरवासिनः राजानः च जित्वा सुवर्णम् रजतम् मौक्तिकानि सुगन्धद्रव्याणि च सम्पाद्य इन्द्रप्रस्थम् प्रति गतवान् दक्षिणदिशि गतः सहदेवः शूरसेनम् मत्स्यदेशम् पटच्चरदेशम् निशादीयानाम् च जित्वा मालुतस्य कुन्तिभोजस्य गृहम् गतवान् ततः अपि बहु धनम् स्वीकृत्य अनेकान् राज्ञः जित्वा माहिष्मतीपुरम् आगतवान् तत्रत्येन राज्ञा नीलेन सह युद्धकरणसमये सहदेवस्य सैन्यम् अग्निग्रस्तम् अभवत् यतः पूर्वम् माहिष्मतीनगरस्य राजा नीलः अग्निकार्यार्थम् पुत्रीम् नियोजितवान् आसीत् अग्निदेवः तस्याः सौन्दर्येण आकृष्टः आसन् ्राह्मणवेषेण तस्याः समीपम् गतवान् आसीत् विषयं ज्ञात्वा नीलः अग्निदेवं भर्त्सितवान् आसीत् तदा अग्निः मूलरूपं धृत्वा आत्मानम् प्रकटितवान् आसीत् नीलः अग्निदेवं साष्टाङ्गं प्रणम्य क्षाम्यतु इति प्रार्थितवान् आसीत् अनन्तरं शास्त्रोत्तरीत्या अग्निदेवेन सह विवाहं निर्वर्तितवान् आसीत् स्वस्य स्वस्य नगरस्य च अग्निभयम् यथा न स्यात् तथा अग्निदेवात् अभयम् प्राप्तवान् आसीत् नीलः तदारभ्य प्रति शत्रवः आगच्छन्ति चेत् तान् अग्निदेवः भस्मसात् करोति स्म सहदेवः दर्भासने उपविश्य होमम् कृत्वा अग्निदेवम् प्रार्थितवान् प्रसन्नः अग्निदेवः सहदेवनीलयोः सन्धानम् कारितवान् नीलः सहदेवाय बहु धनम् गत्वा प्रेषितवान् सहदेवः तथैव अग्रे अग्रे गच्छन् कलिङ्गदेशीयान् ओड्रान् केरलीयान् यान, आन्ध्रीयान् च पराजित्य समुद्रतीरस्य रातानं विभीषणं पराजितवान् तस्मात् अपि बहुधनम् प्राप्य सन्तोषेण इन्द्रप्रस्थं प्रतिगतवान् इन्द्रप्रस्थतः पश्चिमदिशि गतः नकुलः रोहितकदेशस्य राजानम् मयूरं पराजित्य ततः अग्रे शैलीषकदेशम् महेत्तदेशम् च जितवान् दशार्णः शिबिः त्रिगर्तः अम्बष्टः माल्लवः इत्येतेषां देशानाम् राजानः पराजयम् अङ्गीकृतवन्तः एवम् निरन्तरं जयं प्राप्नुवन् नकुलः स्वस्य आगमनवार्तां कृष्णाय प्रेषितवान् ततः मद्रदेशं जित्वा शाकलपुरं च गत्वा మాతుల శల్యే మిలితవాన్ ధర్మరాజేన క్రియమాణు యాగస్ విషయ వివృతవాన్ శల్య మహత సంతోషేణ అనేకాన్ ద్వీపాన్ జితు వరుణస్ ఆధీన్యే స్థితం దేశం కృష్ణేన పూర్వం జితాన్ దేశాన్ జిత్వానకనకైస్ సహ ఇంద్రప్రస్థం ప్రత్యాగవాన్ चतसृषु दिक्षु गत्वा चतुर्भिः अनुजैः आनीतायाः सम्पत्तेः कारणतः धर्मराजस्य कोशागारम् पूर्णम् अभवत् वरुणस्य कुबेरस्य वा यावती सम्पत्तिः भवेत् ततोऽपि अधिका सम्पत्तिः प्राप्ता आसीत् धर्मराजेन एतस्याः सम्पत्तेः आधारेण विना विघ्नम् राजसूययागः निर्वर्तयितुम् शक्यः इति चिन्तयन् धर्मराजः गतचिन्तः जातः तस्य मन्त्रिणः अपि सोत्साहम् उक्तवन्तः यत् राजसूययागम् कर्तुम् एषः सुसमयः इति समाप्तः